अथ श्री शनिवज्रपञ्जरकवचं विनियोगः। ओम अस्य श्री शनैश्चरवज्रपञ्जरकवचस्य कश्यप ऋषिः अनुष्टुप् छन्दः श्री शनैश्चर देवता श्री शनैश्चर प्रीत्यर्थे जपे विनियोगः। नीलांबरो नीलवपुः किरीटे गृध्रस्थितस्त्रासकरो धनुष्मान् चतुर्भुजः सूर्यसुतः प्रसन्नः सदा मम स्याद् वरदः प्रशान्तः। ब्रह्मा उवाच शृण्वद्वऋषयः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य सौरेरिदमनुत्तमं कवचं देवतावासं वज्रपञ्जरसंज्ञकं शनैश्चर प्रीतिकरं सर्वसौभाग्यदायकम्। ओम श्री शनैश्चरः पातु बालं मे सूर्यनन्दनः नेत्रे छायात्मजः पातु पातु कर्णौ यमानुजः नासां वैवस्वतः पातु मुखं मे भास्करः सदा स्निग्धकण्ठश्च मे कण्ठं भुजौ पातु महाभुजः स्कन्धौ पातु शनिश्चैव करौ पातु शुभप्रदः वक्ष्यः पातु यमभ्राता कुक्षिं पात्वसितस्तथा नाभिं ग्रहपतिः पातु मन्दः पातु कटिं तथा ऊरो ममान्तकः पातु यमो जानुयुगं तथा पादौ मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः अंगोपांगानि सर्वाणि रक्षेन्मे सूर्यनन्दनः। इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः न तस्य जायते पीडा प्रीतो भवति सूर्यजः। व्ययजनमा द्वितीयस्थो मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः। अष्टमस्थे सूर्यसुते व्यये जन्म द्वितीयगे कवचं पठते नित्यं न पीडा जायते क्वचित्। इत्येतत् कवचं दिव्यं सौरेर्यन्निर्मितं पुरा द्वादशाष्टजन्मस्थ दोषान्नाशयते सदा जन्मलग्नस्थितान् दोषान् सर्वान्नाशयते प्रभुः। श्रीपितृस्तोत्रम् रुचिरुवाच नमस्येऽहं पितॄन् भक्त्या ये वसन्त्यधिदेवतं देवैरपि हि तर्प्यन्ते ये श्राद्धेषु शतोत्तरे। नमस्येऽहं पितॄन् स्वर्गे ये तर्प्यन्ते महर्षिभिः श्राद्धैर्मनोमयैर्भक्त्या भुक्तिमुक्तिमभीप्सुभिः। नमस्येऽहं पितॄन् स्वर्गे सिद्धाः सन्तर्पयन्ति यान् श्राद्धेषु दिव्यः सकले रूपहारैरनुत्तमे। नमस्येऽहं पितॄन् भक्त्या येऽर्चन्ते गुह्यकैर्दिवि तन्मयत्वेन वाञ्छद्भिर्ऋद्धिमात्यन्तिकीं पराम्। नमस्येऽहं पितॄनमर्त्यैरर्चन्ते भुवि ये सदा श्राद्धेषु श्रद्धयाभीष्टं लोकपुष्टिप्रदायिनः। नमस्येऽहं पितॄन् विप्रैरर्चन्ते भुवि ये सदा वाञ्छिताभीष्टलाभाय प्राजापत्यप्रदायिनः। नमस्येऽहं पितॄन्येवै तर्प्यन्तेरण्यवासिभिः वन्यः श्राद्धैर्यताहारेस्तपो निर्धूतकल्मषे। नमस्येऽहं पितॄन् विप्रैर्नैष्ठिकैर्धर्मचारिभिः ये संयतात्मभिर्नित्यं सन्तर्प्यन्ते समाधिभिः। नमस्येऽहं पितृच्छाद्यैर्राजन्यास्तर्पयन्ति यान् काव्यैरशेषैर्विधिवल्लोक
लोकद्वयफलप्रदान् नमस्तेऽहं पितॄन् वैश्ये रर्चन्ते भुवि ये सदा स्वकर्माभिरतैर्नित्यं पुष्पधूपान्नवारिभिः नमस्तेऽहं पितृच्छाद्ये शूद्रैरपि च भक्तितः सन्तर्प्यते जगत्कृष्ण नाम्नाख्यातः सुकालिनः नमस्तेऽहं पितृच्छाद्ये पाताले ये महासुरे सन्तर्प्यन्ते सुधाहारास्त्यक्तदम्भामदे सदा नमस्तेऽहं पितृच्छाद्ये रर्चन्ते ये रसातले भोगैरशेर्विधिवन्नागे कामानभीप्सुभिः नमस्तेऽहं पितृच्छाद्ये सर्पैः सन्तर्पितान् सदा तत्रैव विधिवन्मर्त्र भोगसम्पत्मन्विते पितॄन्नमस्ये निवसन्ति साक्षात् देवलोके तमगीतले वा तथान्तरिक्षे च सुरारिपूज्यास्ते वै प्रतीच्छन्तु मयोपनीतम् पितॄन्नमस्ये परमार्थभूता ये वै विमाने निवसन्त्यमूर्ताः यजन्ति यानस्तमलैर्मनोभिर्योगीश्वरः क्लेशविमुक्तिहेतून् पितॄन्नमस्ये दिवि ये च मूर्ताः स्वधा भुजः काम्यफलाभिसन्ध्यौ प्रदानशक्ता सकलेप्सितानां विमुक्तिदायेन विसंहितेषु तृप्यन्तु तेऽस्मिन् पितरः समस्ता इच्छावतां ये प्रदिशन्ति कामान् सुरत्वमिन्द्रत्वमितोऽधिकं वा गजाश्वरत्नानि महागृहाणि सोमस्य ये रश्मिषु येऽर्कबिम्बे शुक्ले विमाने च सदा वसन्ति तृप्यन्तु तेऽस्मिन् पितरोन्नतोर्यैर्गन्धादिना पुष्टिमितो व्रजन्तु येषां हुतेऽग्नौ हविषा च तृप्तिर्ये भुञ्जते विप्रशरीरसस्थाः ये पिण्डदानेन मुदं प्रयान्ति तृप्यन्तु तेऽस्मिन् पितरोन्नतो ये खड्गमांसेन सुरैरभीष्टे कृष्णैस्तिलैर्दिव्यमनोहरैश्च कालेन शाकेन महर्षिवर्ये सम्प्रीणितास्ते मुदमत्रयान्तु कव्यान्यशेषाणि च यान्यभीष्टान्यतीव तेषां मम पूजितानां तेषां च सान्निध्यमिहास्तु पुष्प गन्धाम्बुभोज्येषु मया कृतेषु दिने दिने ये प्रतिगृह्णतेर्चां मासान्तपूज्या भुवि येष्टकासु ये वत्सरान्तेऽभ्युदगे च पूज्याः प्रयान्तु ते मे पितरोऽत्र तुष्टिं पूज्या द्विजानां कुमुदेन्दुभासो ये क्षत्रियाणां ज्वलनार्कवर्णाः तथा विशां ये कनकावदाता नीले प्रभाशूद्रजनस्य ये च तेऽस्मिन् समस्ता मम पुष्पगन्ध धूपाम्बुभोज्यादिनिवेदनेन तथाग्निहोमेन च यान्ति तृप्तिं सदा पितृभ्यः प्रणतोऽस्मि तेभ्यः ये देवपूर्वाण्यभितृप्तिहेतोर्स्रन्ते कव्यानि शुभाहृतानि तृप्याश्च ये भूतिसृजो भवन्ति तृप्यन्तु तेऽस्मिन् प्रणतोऽस्मि तेभ्यः रक्षासि भूतान्यसुरास्तथोग्रा त्रिणाशयन्तु त्वशिवं प्रजानाम् आद्यः सुराणा मम रेष पूज्यास्तृप्यन्तु तेऽस्मिन् प्रणतोऽस्मि तेभ्यः नीलाम्बरो नीलवपुः किरीटे गृध्रस्थितस्त्रासकरो धनुष्मान् चतुर्भुजः सूर्यसुतः प्रसन्नः सदा मम स्याद्वरदः प्रशान्तः ब्रह्मा उवाच शृण्वद्वऋषयः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य सौरेरिदमनुत्तमं कवचं देवतावासं वज्रपञ्जरसंज्ञकं
शनैश्चर प्रीतिकरं सर्वसौभाग्यदायकम्। ॐ श्री शनैश्चरः पातु भालं मे सूर्यनन्दनः। नेत्रे छायात्मजः पातु पातु कर्णौ यमानुजः। नासामुएव स्वतः पातु मुखं मे भास्करः सदा। स्निग्धकण्ठश्च मे कण्ठं भुजौ पातु महाभुजः। स्कन्धौ पातु शनिश्चैव करौ पातु शुभप्रदः। वक्ष्यः पातु यमभ्राता कुक्षिं पात्वसितस्तथा। नाभिं गृहपतिः पातु मन्दः पातु कटिं तथा। ऊरो ममान्तकः पातु यमो जानुयुगं तथा। पादौ मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः। अङ्गोपाङ्गानि सर्वाणि रक्षेन्मे सूर्यनन्दनः। इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः। न तस्य जायते पीडा प्रीतो भवति सूर्यजः। व्ययजनमा द्वितीयस्थो मृत्युस्थानगतोऽपि वा। कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः। अष्टमस्थे सूर्यसुते व्यये जन्म द्वितीयगे। कवचं पठते नित्यं न पीडा जायते क्वचित्। इत्येतत् कवचं दिव्यं सौरेर्यन्निर्मितं पुरा। द्वादशाष्टजन्मस्थ दोषान्नाशयते सदा। जन्मलग्नस्थितान् दोषान् सर्वान्नाशयते प्रभुः। श्रीपितृस्तोत्रम् रुचिरुवाच। नमस्येऽहं पितॄन् भक्त्या ये वसन्त्यधिदेवतम्। देवैरपि हि तर्प्यन्ते ये श्राद्धेषु शतोत्तरे। नमस्येऽहं पितॄन् स्वर्गे ये तर्प्यन्ते महर्षिभिः। श्राद्धैर्मनोमयैर्भक्त्या भुक्तिमुक्तिमभीप्सुभिः। नमस्येऽहं पितॄन् स्वर्गे सिद्धाः सन्तर्पयन्ति यान्। श्राद्धेषु दिव्यः सकले रूपहारैरनुत्तमे। नमस्येऽहं पितॄन् भक्त्या येऽर्चन्ते गुह्यकैर्दिवि। तन्मयत्वेन वाञ्छद्भिर्ऋद्धिमात्यन्तिकीं परां। नमस्येऽहं पितॄनमर्त्यैरर्चन्ते भुवि ये सदा। श्राद्धेषु श्रद्धयाभीष्टं लोकपुष्टिप्रदायिनः। नमस्येऽहं पितॄन् विप्रैरर्चन्ते भुवि ये सदा। वाञ्छिताभीष्टलाभाय प्राजापत्यप्रदायिनः। नमस्येऽहं पितॄन्येवै तर्प्यन्तेरण्यवासिभिः। वन्यः श्राद्धैर्यताहारेस्तपो निर्धूतकल्मषे। नमस्येऽहं पितॄन् विप्रैर्नैष्ठिकैर्धर्मचारिभिः। ये संयतात्मभिर्नित्यं सन्तर्प्यन्ते समाधिभिः। नमस्येऽहं पितृच्छाद्यैर्राजन्यास्तर्पयन्ति यान्। काव्यैरशेषैर्विधिवल्लोकद्वयफलप्रदान्। नमस्येऽहं पितॄन् वैश्यैरर्चन्ते भुवि ये सदा। स्वकर्माभिरतैर्नित्यं पुष्पधूपान्नवारिभिः। नमस्येऽहं पितृच्छाद्यै शूद्रैरपि च भक्तितः। सन्तर्प्यते जगत्कृष्ण नाम्नाख्यातः सुकालिनः। नमस्येऽहं पितृच्छाद्यै पाताले ये महासुरे। सन्तर्प्यन्ते सुधाहारास्त्यक्तदम्भामदे सदा। नमस्येऽहं पितृच्छाद्यै रर्चन्ते ये रसातले। भोगैरशेर्विधिवन्नागे कामानभीप्सुभिः। नमस्येऽहं पितृच्छाद्यै सर्पैः सन्तर्पितान् सदा। तत्रैव विधिवन्मन्त्र
भोगसम्पत्मन्विते पितृन्नमस्ये निवसन्ति साक्षात् देवलोके तमगीतले वा तथान्तरिक्षे च सुरारिपूज्यास्ते वै प्रतीच्छन्तु मयोपनीतम् पितृन्नमस्ये परमार्थभूता ये वै विमाने निवसन्त्यमूर्ताः यजन्ति यानस्तमलैर्मनोभिर्योगीश्वरः क्लेशविमुक्तिहेतून् पितृन्नमस्ये दिव्ये च मूर्ताः स्वधा भुजः काम्यफलाभिसन्ध्यौ प्रदानशक्ता सकलेप्सितानां विमुक्तिदायेन विसंहितेषु तृप्यन्तु तेऽस्मिन् पितरः समस्ता इच्छावतां ये प्रदिशन्ति कामान् सुरत्वमिन्द्रत्वमितोऽधिकं वा गजाश्वरत्नानि महागृहाणि सोमस्य ये रश्मिसूयैर्कबिम्बे शुक्ले विमाने च सदा वसन्ति तृप्यन्तु तेऽस्मिन् पितरोन्नतोर्यैर्गन्धादिना पुष्टिमितो व्रजन्तो येषां हुतेऽग्नौ हविषा च तृप्तिर्ये भुञ्जते विप्रशरीरसंस्थाः ये पिण्डदानेन मुदं प्रयान्ति तृप्यन्तु तेऽस्मिन् पितरोन्नतो ये खड्गमांसेन सुरैरभीष्टे कृष्णैस्तिलैर्दिव्यमनोहरैश्च कालेन शाकेन महर्षिवर्ये सम्प्रीणितास्ते मुदमत्रयान्तु कव्यान्यशेषाणि च यान्यभीष्टान्यतीव तेषां मम पूजितानां तेषां च सान्निध्यमिहास्तु पुष्प गन्धाम्बुभोज्येषु मया कृतेषु दिने दिने ये प्रतिगृह्णतेर्चां मासान्तपूज्या भुवि येष्टकासु ये वत्सरान्तेऽभ्युदगे च पूज्याः प्रयान्तु ते मे पितरोऽत्र तुष्टिं पूज्या द्विजानां कुमुदेन्दुभासो ये क्षत्रियाणां ज्वलनार्कवर्णाः तथा विशां ये कनकावदाता नीले प्रभाशूद्रजनस्य ये च तेऽस्मिन् समस्ता मम पुष्पगन्ध धूपाम्बुभोज्यादिनिवेदनेन तथाग्निहोमेन च यान्ति तृप्तिं सदा पितृभ्यः प्रणतोऽस्मि तेभ्यः ये देवपूर्वाण्यभितृप्तिहेतोर्स्रन्ते कव्यानि शुभाहृतानि तृप्याश्च ये भूतिसृजो भवन्ति तृप्यन्तु तेऽस्मिन् प्रणतोऽस्मि तेभ्यः रक्षासि भूतान्यसुरास्तथोग्रा त्रिर्णाशयन्तो त्वशिवं प्रजानाम् आद्यः सुराणा मम रेष पूज्यास्तृप्यन्तु तेऽस्मिन् प्रणतोऽस्मि तेभ्यः नीलाम्बरो नीलवपुः किरीटे गृध्रस्थितस्त्रासकरो धनुष्मान् चतुर्भुजः सूर्यसुतः प्रसन्नः सदा मम स्याद्वरदः प्रशान्तः ब्रह्मा उवाच शृण्वन्ऋषयः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य सौरेरिदमनुत्तमं कवचं देवतावासं वज्रपञ्जरसंज्ञकं शनैश्चरप्रीतिकरं सर्वसौभाग्यदायकम् ॐ श्री शनैश्चरः पातु भालं मे सूर्यनन्दनः नेत्रे छायात्मजः पातु पातु कर्णौ यमानुजः नासामुएव स्वतः पातु मुखं मे भास्करः सदा स्निग्धकण्ठश्च मे कण्ठं भुजौ पातु महाभुजः स्कन्धौ पातु शनिश्चैव करौ पातु शुभप्रदः वक्ष्यः पातु यमभ्राता कुक्षिं पात्वसितस्तथा नाभिं ग्रहपतिः पातु मन्दः पातु कटिं तथा ऊरो ममान्तकः पातु यमो जानुयुगं तथा पादौ मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः
अंगोपांगानि सर्वाणि रक्षेन्मे सूर्यनंदनः। इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः न तस्य जायते पीडा प्रीतो भवति सूर्यजः। व्ययजनमा द्वितीयस्थो मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः। अष्टमस्थे सूर्यसुते व्यये जन्म द्वितीयगे कवचं पठते नित्यं न पीडा जायते क्वचित्। इत्येतत् कवचं दिव्यं सौरेर्यन्निर्मितं पुरा द्वादशाष्टजन्मस्थ दोषान्नाशयते सदा। जन्मलग्नस्थितान् दोषान् सर्वान्नाशयते प्रभुः। श्रीपितृस्तोत्र रुचिरुवाच नमस्येऽहं पितॄन् भक्त्या ये वसन्त्यधिदेवता देवैरपि हि तर्प्यन्ते ये श्राद्धेषु शतोत्तरे। नमस्येऽहं पितॄन् स्वर्गे ये तर्प्यन्ते महर्षिभिः श्राद्धैर्मनोमयैर्भक्त्या भुक्तिमुक्तिमभीप्सुभिः। नमस्येऽहं पितॄन् स्वर्गे सिद्धाः सन्तर्पयन्ति यान् श्राद्धेषु दिव्यः सकले रूपहारैरनुत्तमे। नमस्येऽहं पितॄन् भक्त्या येऽर्चन्ते गुह्यकैर्दिवि तन्मयत्वेन वाञ्छद्भिर्ऋद्धिमात्यन्तिकीं पराम्। नमस्येऽहं पितॄनमर्त्यैरर्चन्ते भुवि ये सदा श्राद्धेषु श्रद्धयाभीष्टं लोकपुष्टिप्रदायिनः। नमस्येऽहं पितॄन् विप्रैरर्चन्ते भुवि ये सदा वाञ्छिताभीष्टलाभाय प्राजापत्यप्रदायिनः। नमस्येऽहं पितॄन्येवै तर्प्यन्तेरण्यवासिभिः वन्यः श्राद्धैर्यताहारेस्तपो निर्धूतकल्मषे। नमस्येऽहं पितॄन् विप्रैर्नैष्ठिकैर्धर्मचारिभिः ये संयतात्मभिर्नित्यं सन्तर्प्यन्ते समाधिभिः। नमस्येऽहं पितृच्छाद्यैर्राजन्यास्तर्पयन्ति यान् काव्यैरशेषैर्विधिवल्लोकद्वयफलप्रदान्। नमस्येऽहं पितॄन् वैश्यैरर्चन्ते भुवि ये सदा स्वकर्माभिरतैर्नित्यं पुष्पधूपान्नवारिभिः। नमस्येऽहं पितृच्छाद्यै शूद्रैरपि च भक्तितः सन्तर्प्यते जगत्कृष्ण नाम्नाख्यातः सुकालिनः। नमस्येऽहं पितृच्छाद्ये पाताले ये महासुरे सन्तर्प्यन्ते सुधाहारास्त्यक्तदम्भामदे सदा। नमस्येऽहं पितृच्छाद्ये रर्चन्ते ये रसातले भोगैरशेर्विधिवन्नागे कामानभीप्सुभिः। नमस्येऽहं पितृच्छाद्ये सर्पैः सन्तर्पितान् सदा तत्रैव विधिवन्मर्त्र भोगसम्पत्मन्विते। पितॄन्नमस्ये निवसन्ति साक्षाद् देवलोके तमगीतले वा तथान्तरिक्षे च सुरारिपूज्यास्ते वै प्रतीच्छन्तु मयोपनीतम्। पितॄन्नमस्ये परमार्थभूता ये वै विमाने निवसन्त्यमूर्ताः यजन्ति यानस्तमलैर्मनोभिर्योगीश्वरः क्लेशविमुक्तिहेतून्। पितॄन्नमस्ये दिवि ये च मूर्ताः स्वधा भुजः काम्यफलाभिसन्ध्यौ प्रदानशक्ता सकलेप्सितानां विमुक्तिदायेन विसंहितेषु। तृप्यन्तु तेऽस्मिन् पितरः समस्ता इच्छावतां ये प्रदिशन्ति कामान्। सुरत्वमिन्द्रत्वमितोऽधिकं वा
गजाश्वरत्नानि महागृहाणि सोमस्य ये रश्मिषु येऽर्कबिम्बे शुक्ले विमाने च सदा वसन्ति तृप्यन्तु तेऽस्मिन् पितरोन्नतोर्यैर्गन्धादिना पुष्टिमितो व्रजन्तो येषां हुतेऽग्नौ हविषा च तृप्तिर्ये भुञ्जते विप्रशरीरसस्थाः ये पिण्डदानेन मुदं प्रयान्ति तृप्यन्तु तेऽस्मिन् पितरोन्नतो ये खड्गमांसेन सुरैरभीष्टे कृष्णैस्तिलैर्दिव्यमनोहरैश्च कालेन शाकेन महर्षिवर्ये सम्प्रीणितास्ते मुदमत्रयान्तु कव्यान्यशेषाणि च यान्यभीष्टान्यतीव तेषां मम पूजितानां तेषां च सान्निध्यमिहास्तु पुष्प गन्धाम्बुभोज्येषु मया कृतेषु दिने दिने ये प्रतिगृह्णतेर्चां मासान्तपूज्या भुवि येष्टकासु ये वत्सरान्तेऽभ्युदगे च पूज्याः प्रयान्तु ते मे पितरोऽत्र तुष्टिं पूज्या द्विजानां कुमुदेन्दुभासो ये क्षत्रियाणां ज्वलनार्कवर्णाः तथा विशां ये कनकावदाता नीली प्रभाशूद्रजनस्य ये च तेऽस्मिन् समस्ता मम पुष्पगन्ध धूपाम्बुभोज्यादिनिवेदनेन तथाग्निहोमेन च यान्ति तृप्तिं सदा पितृभ्यः प्रणतोऽस्मि तेभ्यः ये देवपूर्वाण्यभितृप्तिहेतोर्स्रन्ते कव्यानि शुभाहृतानि तृप्याश्च ये भूतिसृजो भवन्ति तृप्यन्तु तेऽस्मिन् प्रणतोऽस्मि तेभ्यः रक्षासि भूतान्यसुरास्तथोग्रा त्रिणाशयन्तो त्वशिवं प्रजानाम् आद्यः सुराणा मम रेष पूज्यास्तृप्यन्तु तेऽस्मिन् प्रणतोऽस्मि तेभ्यः नीलाम्बरो नीलवपुः किरीटे गृध्रस्थितस्त्रासकरो धनुष्मान् चतुर्भुजः सूर्यसुतः प्रसन्नः सदा मम स्याद्वरदः प्रशान्तः ब्रह्मा उवाच शृण्वद्वऋषयः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य सौरेरिदमनुत्तमं कवचं देवतावासं वज्रपञ्जरसंज्ञकं शनैश्चरप्रीतिकरं सर्वसौभाग्यदायकम् ॐ श्री शनैश्चरः पातु भालं मे सूर्यनन्दनः नेत्रे छायात्मजः पातु पातु कर्णौ यमानुजः नासामुएव स्वतः पातु मुखं मे भास्करः सदा स्निग्धकण्ठश्च मे कण्ठं भुजौ पातु महाभुजः स्कन्धौ पातु शनिश्चैव करौ पातु शुभप्रदः वक्ष्यः पातु यमभ्राता कुक्षिं पात्वसितस्तथा नाभिं ग्रहपतिः पातु मन्दः पातु कटिं तथा ऊरो ममान्तकः पातु यमो जानुयुगं तथा पादौ मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः अंगोपांगानि सर्वाणि रक्षेन्मे सूर्यनन्दनः इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः न तस्य जायते पीडा प्रीतो भवति सूर्यजः व्ययजनमाद्वितीयस्थो मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः अष्टमस्थे सूर्यसुते व्यये जन्मद्वितीयगे कवचं पठते नित्यं न पीडा जायते क्वचित् इत्येतत् कवचं दिव्यं सौरेर्यन्निर्मितं पुरा द्वादशाष्टजन्मस्थ दोषान्नाशयते सदा जन्मलग्नस्थितान् दोषान्
सर्वान्नाशयते प्रभुः। श्रीपितृस्तोत्र रुचिरुवाच नमस्येऽहं पितॄन् भक्त्या ये वसन्त्यधिदेवता देवैरपि हि तर्प्यन्ते ये श्राद्धेषु शतोत्तरे। नमस्येऽहं पितॄन् स्वर्गे ये तर्प्यन्ते महर्षिभिः श्राद्धैर्मनोमयैर्भक्त्या भुक्तिमुक्तिमभीप्सुभिः। नमस्येऽहं पितॄन् स्वर्गे सिद्धाः सन्तर्पयन्ति यान् श्राद्धेषु दिव्यः सकले रूपहारैरनुत्तमे। नमस्येऽहं पितॄन् भक्त्या येऽर्चन्ते गुह्यकैर्दिवि तन्मयत्वेन वाञ्छद्भिर्ऋद्धिमात्यन्तिकीं परां। नमस्येऽहं पितॄनमर्त्ये रर्चन्ते भुवि ये सदा श्राद्धेषु श्रद्धयाभीष्टां लोकपुष्टिप्रदायिनः। नमस्येऽहं पितॄन् विप्रैर्रर्चन्ते भुवि ये सदा वाञ्छिताभीष्टलाभाय प्राजापत्यप्रदायिनः। नमस्येऽहं पितॄन्येवै तर्प्यन्तेरण्यवासिभिः वन्यः श्राद्धैर्यताहारेस्तपो निर्धूतकल्मषे। नमस्येऽहं पितॄन् विप्रैर्नैष्ठिकैर्धर्मचारिभिः ये संयतात्मभिर्नित्यं सन्तर्प्यन्ते समाधिभिः। नमस्येऽहं पितृच्छाद्ये राजन्यास्तर्पयन्ति यान् काव्यैरशेषैर्विधिवल्लोकद्वयफलप्रदान्। नमस्येऽहं पितॄन् वैश्ये रर्चन्ते भुवि ये सदा स्वकर्माभिरतैर्नित्यं पुष्पधूपान्नवारिभिः। नमस्येऽहं पितृच्छाद्ये शूद्रैरपि च भक्तितः सन्तर्प्यते जगत्कृष्ण नाम्नाख्यातः सुकालिनः। नमस्येऽहं पितृच्छाद्ये पाताले ये महासुरे सन्तर्प्यन्ते सुधाहारास्त्यक्तदम्भामदे सदा। नमस्येऽहं पितृच्छाद्ये रर्चन्ते ये रसातले भोगैरशेर्विधिवन्नागे कामानभीप्सुभिः। नमस्येऽहं पितृच्छाद्ये सर्पैः सन्तर्पितान् सदा तत्रैव विधिवन्मर्त्र भोगसम्पत्मन्विते। पितॄन्नमस्ये निवसन्ति साक्षात् देवलोके तमगीतले वा तथान्तरिक्षे च सुरारिपूज्यास्ते वै प्रतीच्छन्तु मयोपनीतम्। पितॄन्नमस्ये परमार्थभूता ये वै विमाने निवसन्त्यमूर्ताः यजन्ति यानस्तमलैर्मनोभिर्योगीश्वरः क्लेशविमुक्तिहेतून्। पितॄन्नमस्ये दिव्ये च मूर्ताः स्वधा भुजः काम्यफलाभिसन्ध्यौ प्रदानशक्ता सकलेप्सितानां विमुक्तिदायेन विसंहितेषु। तृप्यन्तु तेऽस्मिन् पितरः समस्ता इच्छावतां ये प्रदिशन्ति कामान्। सुरत्वमिन्द्रत्वमितोऽधिकं वा गजाश्वरत्नानि महागृहाणि। सोमस्य ये रश्मिषु येऽर्कबिम्बे शुक्ले विमाने च सदा वसन्ति। तृप्यन्तु तेऽस्मिन् पितरोन्नतोर्यैर्गन्धादिना पुष्टिमितो व्रजन्तो। येषां हुतेऽग्नौ हविषा च तृप्तिर्ये भुञ्जते विप्रशरीरसंस्थाः ये पिण्डदानेन मुदं प्रयान्ति। तृप्यन्तु तेऽस्मिन् पितरोन्नतो ये खड्गमांसेन सुरैरभीष्टे कृष्णैस्तिलैर्दिव्यमनोहरैश्च कालेन शाकेन महर्षिवर्ये सम्प्रीणितास्ते मुदमत्रयान्तु। कव्यान्यशेषाणि च यान्यभीष्टान्यतीव तेषां मम पूजितानां
तेषाञ्च सान्निध्यमिहास्तु पुष्प गन्धाम्बुभोज्येषु मया कृतेषु दिने दिने ये प्रतिगृह्णतेर्चां मासान्त पूज्या भुवि येष्टकासु ये वत्सरान्तेभ्युदगे च पूज्याः प्रयान्तु ते मे पितरोऽत्र तुष्टिं पूज्या द्विजानां कुमुदेन्दुभासो ये क्षत्रियाणां ज्वलनार्कवर्णाः तथा विशां ये कनकावदाता नीले प्रभाशूद्रजनस्य ये च तेऽस्मिन् समस्ता मम पुष्पगन्ध धूपाम्बुभोज्यादिनिवेदनेन तथाग्निहोमेन च यान्ति तृप्तिं सदा पितृभ्यः प्रणतोऽस्मि तेभ्यः ये देवपूर्वाण्यभितृप्तिहेतोर्स्रन्ते कव्यानि शुभाहृतानि तृप्याश्च ये भूतिसृजो भवन्ति तृप्यन्तु तेऽस्मिन् प्रणतोऽस्मि तेभ्यः रक्षासि भूतान्यसुरास्तथोग्रा त्रिणाशयन्तो त्वशिवं प्रजानाम् आद्यः सुराणा मम रेष पूज्यास्तृप्यन्तु तेऽस्मिन् प्रणतोऽस्मि तेभ्यः नीलाम्बरो नीलवपुः किरीटे गृध्रस्थितस्त्रासकरो धनुष्मान् चतुर्भुजः सूर्यसुतः प्रसन्नः सदा मम स्याद्वरदः प्रशान्तः ब्रह्मा उवाच शृण्वन्वृषयः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य सौरेरिदमनुत्तमं कवचं देवतावासं वज्रपञ्जरसंज्ञकं शनैश्चर प्रीतिकरं सर्वसौभाग्यदायकम् ॐ श्री शनैश्चरः पातु भालं मे सूर्यनन्दनः नेत्रे छायात्मजः पातु पातु कर्णौ यमानुजः नासां वैवस्वतः पातु मुखं मे भास्करः सदा स्निग्धकण्ठश्च मे कण्ठं भुजौ पातु महाभुजः स्कन्धौ पातु शनिश्चैव करौ पातु शुभप्रदः वक्ष्यः पातु यमभ्राता कुक्षिं पात्वसितस्तथा नाभिं ग्रहपतिः पातु मन्दः पातु कटिं तथा ऊरो ममान्तकः पातु यमो जानुयुगं तथा पादौ मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः अंगोपांगानि सर्वाणि रक्षेन्मे सूर्यनन्दनः इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः न तस्य जायते पीडा प्रीतो भवति सूर्यजः व्ययजनमाद्वितीयस्थो मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः अष्टमस्थे सूर्यसुते व्यये जन्मद्वितीयगे कवचं पठते नित्यं न पीडा जायते क्वचित् इत्येतत् कवचं दिव्यं सौरेर्यन्निर्मितं पुरा द्वादशाष्टजन्मस्थ दोषान्नाशयते सदा जन्मलग्नस्थितान् दोषान् सर्वान्नाशयते प्रभुः। श्रीपितृस्तोत्रम् रुचिरुवाच नमस्येऽहं पितॄन् भक्त्या ये वसन्त्यधिदेवतां देवैरपि हि तर्प्यन्ते ये श्राद्धेषु शतोत्तरे नमस्येऽहं पितॄन् स्वर्गे ये तर्प्यन्ते महर्षिभिः श्राद्धैर्मनोमयैर्भक्त्या भुक्तिमुक्तिमभीप्सुभिः नमस्येऽहं पितॄन् स्वर्गे सिद्धाः सन्तर्पयन्ति यान् श्राद्धेषु दिव्यः सकले रूपहारैरनुत्तमे नमस्येऽहं पितॄन् भक्त्या येऽर्चन्ते गुह्यकैर्दिवि तन्मयत्वेन वाञ्छद्भिर्ऋद्धिमात्यन्तिकीं परां नमस्येऽहं पितॄन् मर्त्ये
रर्चन्ते भुवि ये सदा श्राद्धेषु श्रद्धयाभीष्टं लोकपुष्टिप्रदायिनः नमस्तेऽहं पितॄन् विप्रैर्रर्चन्ते भुवि ये सदा वाञ्छिताभीष्टलाभाय प्राजापत्यप्रदायिनः नमस्तेऽहं पितॄन्येवै तर्प्यन्तेरण्यवासिभिः वन्यः श्राद्धैर्यताहारेस्तपो निर्धूतकल्मषे नमस्तेऽहं पितॄन् विप्रैर्नैष्ठिकैर्धर्मचारिभिः ये संयतात्मभिर्नित्यं सन्तर्प्यन्ते समाधिभिः नमस्तेऽहं पितृच्छाद्यैर्राजन्यास्तर्पयन्ति यान् काव्यैरशेषैर्विधिवल्लोकद्वयफलप्रदान् नमस्तेऽहं पितॄन् वैश्यैर्रर्चन्ते भुवि ये सदा स्वकर्माभिरतैर्नित्यं पुष्पधूपान्नवारिभिः नमस्तेऽहं पितृच्छाद्यै शूद्रैरपि च भक्तितः सन्तर्प्यते जगत्कृष्ण नाम्नाख्यातः सुकालिनः नमस्तेऽहं पितृच्छाद्यै पाताले ये महासुरे सन्तर्प्यन्ते सुधाहारास्त्यक्तदम्भामदे सदा नमस्तेऽहं पितृच्छाद्यै रर्चन्ते ये रसातले भोगैरशेर्विधिवन्नागे कामानभीप्सुभिः नमस्तेऽहं पितृच्छाद्यै सर्पैः सन्तर्पितान् सदा तत्रैव विधिवन्मर्त्र भोगसम्पत्मन्विते पितॄन्नमस्ये निवसन्ति साक्षात् देवलोके तमगीतले वा तथान्तरिक्षे च सुरारिपूज्यास्ते वै प्रतीच्छन्तु मयोपनीतम् पितॄन्नमस्ये परमार्थभूता ये वै विमाने निवसन्त्यमूर्ताः यजन्ति यानस्तमलैर्मनोभिर्योगीश्वरः क्लेशविमुक्तिहेतून् पितॄन्नमस्ये दिवि ये च मूर्ताः स्वधा भुजः काम्यफलाभिसन्ध्यौ प्रदानशक्ता सकलेप्सितानां विमुक्तिदायेन विसंहितेषु तृप्यन्तु तेऽस्मिन् पितरः समस्ता इच्छावतां ये प्रदिशन्ति कामान् सुरत्वमिन्द्रत्वमितोऽधिकं वा गजाश्वरत्नानि महागृहाणि सोमस्य ये रश्मिषु येऽर्कबिम्बे शुक्ले विमाने च सदा वसन्ति तृप्यन्तु तेऽस्मिन् पितरोन्नतोर्यैर्गन्धादिना पुष्टिमितो व्रजन्तु येषां हुतेऽग्नौ हविषा च तृप्तिर्ये भुञ्जते विप्रशरीरसंस्थाः ये पिण्डदानेन मुदं प्रयान्ति तृप्यन्तु तेऽस्मिन् पितरोन्नतो ये खड्गमांसेन सुरैरभीष्टे कृष्णैस्तिलैर्दिव्यमनोहरैश्च कालेन शाकेन महर्षिवर्ये सम्प्रीणितास्ते मुदमत्रयान्तु कव्यान्यशेषाणि च यान्यभीष्टान्यतीव तेषां मम पूजितानां तेषां च सान्निध्यमिहास्तु पुष्प गन्धाम्बुभोज्येषु मया कृतेषु दिने दिने ये प्रतिगृह्णतेर्चां मासान्तपूज्या भुवि येष्टकासु ये वत्सरान्तेऽभ्युदगे च पूज्याः प्रयान्तु ते मे पितरोऽत्र तुष्टिं पूज्या द्विजानां कुमुदेन्दुभासो ये क्षत्रियाणां ज्वलनार्कवर्णाः तथा विशां ये कनकावदाता नीले प्रभाशूद्रजनस्य ये च तेऽस्मिन् समस्ता मम पुष्पगन्ध धूपाम्बुभोज्यादिनिवेदनेन तथाग्निहोमेन च यान्ति तृप्तिं सदा पितृभ्यः प्रणतोऽस्मि तेभ्यः ये देवपूर्वाण्यभितृप्तिहेतोर्स्रन्ते कव्यानि शुभाहृतानि
तृप्याश्च ये भूतिसृजो भवन्ति तृप्यन्तु तेऽस्मिन् प्रणतोऽस्मि तेभ्यः रक्षासि भूतान्यसुरास्तथोग्रा त्रिणाशयन्तो त्वशिवं प्रजानाम् आद्यः सुराणा ममरेश पूज्यास्तृप्यन्तु तेऽस्मिन् प्रणतोऽस्मि तेभ्यः।